महिम्न पारन्ते परम विदुषो यद्य सदृशे स्तुतिर्ब्रह्मादीनामपि तदवसन्नास्त्वयि गिरः अथा वाच्यः सर्वा स्वमति परिणामावधिगृणन् ममाप्येष स्तोत्रे हर निरपवादः परिकरः अतीतः पन्थानम् तव च महिमा वाङ्मनसयोः अतद्व्यावृत्यायम् चकितमभिधत्ते श्रुतिरपि स कस्य स्तोतव्य कतिविधगुणः कस्य विषयः पदे त्वरुवाचीने पतति नमनः कस्य न वचः मधुष्पीतावाच परममृतम् निर्मितवतः तव ब्रह्मन् किं वागपि सुरगुरोर्विस्मयपदम् मम त्वेतां वाणीं गुणकथनपुण्येन भवतः पुनामित्यर्थेऽस्मिन् पुरमथन बुद्धिर्व्यवसिता तवैश्वर्यं यत्त जगदुदय रक्षा प्रलयकृत् त्रयी वस्तु व्यक्तं तिसृषु गुणभिन्नासु तनुषु अभव्यानामस्मिन् वरद रमणीयामरमणी विहन्तुं व्याक्रोशीं विदधत इहैके जडधियः किमिह किङ्काय स खलु किमुपाय त्रिभुवनम् किमाधारो धाता सृजति किमुपादान इति च अतर्क्यैश्वर्ये त्वयि अनवसरदुस्थो हत धियः कुतर्कोऽयम् काश्चिन्मुखरयति मोहाय जगतः अजन्मानो लोका किमवयववन्तोऽपि जगता अधिष्ठातारम् किम् भवविधिरनादृत्य भवति अनीशो वा कुर्याद्भुवन जननेकः परिकरः यतो मन्दास्त्वाम् प्रत्यमरवरसं शेरत इमे त्रयी साङ्ख्यम् योग पशुपतिमतौ वैष्णवमिति प्रभिन्ने प्रस्थाने परमिदमदः पथ्यमिति च रुचीनाम् वैचित्र्यात् ऋजुकुटिलनापतजुषा नृणामेको गम्यस्त्वमसि पयसामर्णव इव महोक्षकट्वाङ्गम् परशुरजिनम् भस्मफणिनः कपालम् चेतीय तव वरदतन्त्रोपकरणम् सुरास्ताम् ताम् वृद्धिम् ददति तु भूप्रणिहिता न हि स्वात्मा रामम् विषयमृगतृष्णा भ्रमयति ध्रुवम् कश्चित् सर्वम् सकलमपरस्त्वध्रुवमिदम् परोद्रव्याद्रव्ये जगति गदति व्यस्तविषये समस्तेऽप्येतस्मिन् पुरमथनतैर्विस्मित इव स्तुवन् जिह्रेमि त्वाम् न खलु ननु धृष्टा मुखरत तवैश्वर्यम् यत्नाद्यदुपरिविरिञ्चिर्हरिरदः परिच्चेत्तुम् यातावनलमनलस्कन्दवपुषः
ततो भक्ति श्रद्धा भर गुरु गृणुभ्याम गिरीशयत स्वयं तस्थेताभ्याम तव किमनुवृत्तिर्न फलति अयत्नादासाद्य त्रिभुवनमवैरव्यतिकरम् दशास्यो यद्बाहो न भृतरणकण्डो परवशा शिरः पद्मश्रेणीरचितचरणाम्भोरुहबलेः स्थिरायास्त्वद्भक्तेः त्रिपुरहरविस्फोर्जितमिदम् अमुष्यत्वत्सेवा समधिकससारम् भुजवनम् बलात् कैलासेऽपि त्वदधिवसतौ विक्रमयतः अलभ्यापाताले पलसि चलिताङ्गुष्टशिरसि प्रतिष्ठा त्वय्यासि ध्रुवमुपचितो मुह्यति खलः यदृद्धिम् सुत्राम्णो वरद परमोच्चैरपि सति अधश्चक्रे बाणा परिजन विधेयत्त्रिभुवनः न तच्चित्रम् तस्मिन् वरिवसितरे त्वच्चरणयोः न कस्यावुन्नत्यै भवति शिरसस्त्वय्यवनतिः अखाण्ड ब्रह्माण्ड क्षयचकित देवासुर कृपा विधेयस्यासीद्य त्रिनयन विषम् संहृतवतः सकल्माष कण्ठे तव न कुरुते न श्रियमहो विकारोऽपि श्लाघ्यो भुवन भयभङ्ग व्यसनिनः असिद्धार्ता नैव क्वचिदपि स देवासुरनरे निवर्तन्ते नित्यम् जगति जयिनो यस्य विशिखाः स पश्यन्नीशत्वाम् इतरसुरसाधारणमभूत् स्मरस्मर्तव्यात्मा न हि वशिषुपत्यः परिभवः महीपादाघाता व्रजति सहसा संशयपदम् पदम् विष्णोर्भ्राम्य भुजपरिघरुग्णग्रहगणम् मुहुर्द्यौर्दौस्त्यम् यात्यनिभृतजटा ताडिततटा जगद्रक्षायै त्वम् नटसि ननु वामैव विभुता वियद्व्यापीतारा गणगुणितफेनोद्गमरुचिः प्रवाहो वाराम्य पृषतलघुदृष्टशिरसिते जगद्वीपाकारम् जलधिवलयम् तेन कृतमिति अनेनैवोन्नेयम् धृतमहिमदिव्यम् तव वपुः रथक्षोणीयन्ता शतधृतिरगेन्द्रो धनुरथो रथाङ्गे चन्द्रार्कौ रथचरणपाणिशर इति दिदक्षोऽस्ते कोऽयम् त्रिपुरतृणमाडम्बरविधिः विधेयै क्रीडन्त्यो न खलु परतन्त्रा प्रबुधियः हरिस्ते साहस्रम् कमलबलिमाधाय पदयोः यदेकोने तस्मिन् निजमुदहरन्नेत्रकमलम् गतो भक्त्युद्रेकः परिणतिमसौ चक्रवपुषा त्रयाणाम् रक्षायै त्रिपुरहरजागति जगता क्रतौ ते जाग्र त्वमसि फलयोगे क्रतुमता
क्व कर्म प्रध्वक्तं फलति पुरुषाराधनमृते अतस्त्वां संप्रेक्ष्य क्रतुषु फलदान प्रतिभुवम् श्रुतौ श्रद्धां बद्ध्वा दृढपरिकरः कर्मसु जनः क्रिया दक्षो दक्ष क्रतुपतिरधीशस्तनुभृता ऋषीणामार्त्विज्यं शरणदसदस्या सुरगणाः क्रतुभ्रंशस्त्वत्त क्रतुफलविधानव्यसनिनः ध्रुवं कर्तुश्रद्धा विधुरमभिचाराय हि मखाः प्रजानाथं नाथ प्रथमभविकं स्वां दुहितरम् गतं रोहिद्भूतां रिरमैषु मृष्यस्य वपुषा धनुष्पाणेर्यातं दिनमपि सपत्राकृतममुम् प्रसन्तं तेद्यापि त्यजति न मृगव्याधरबसः स्वलावण्या शंसा धृतधनुषमह्नाय तृणवत् पुरप्लुष्टं दृष्ट्वा पुरमथनपुष्पायुधमपि यदि त्रैणं देवी यमनिरतदेहार्दघटनात् अवैति त्वामद्धावत वरदमुग्धा युवतयः श्मशानेष्वा क्रीडा स्मरहरपिशाचः सहचराः चिताभस्मालेपस्रगपि नृकरोटीपरिकरः अमङ्गल्यं शीलं तव भवतु नामैवमखिलम् तथापि स्मर्तॄणां वरद परमं मङ्गलमसि मनः प्रत्यक्चित्ते समिधमवधायत्तमरुतः प्रहृष्यत् रोमाण प्रमदसलिलोत्सङ्गितदृशः यदा लोक्याह्लादं ह्रदयिव निमज्जामृतमये ददत्यन्तस्तत्त्वं किमपयमिनत्तत् किल भवान् त्वमर्कस्त्वं सोम त्वमसि पवनस्त्वं हुतवहः त्वमापस्त्वं व्योम त्वमुधरणिरात्मा त्वमिति च परिच्छिन्नामेवं त्वयि परिणता बिभ्रतु गिरम् न विद्मस्तत्तत्त्वं वयमिह तु यत् त्वं न भवसि त्रयीं तिस्रो वृत्तिस्त्रिभुवनमथो त्रीनपि सुरान् अकाराद्यैवर्णैस्त्रिभिरभिदधत्तीर्णविकृति तुरीयन्ते धाम ध्वनिभिरवरुन्धानमणुभिः समस्तं व्यस्तत्वां शरणदगृणात्योमिति पदम् भवः शर्वो रुद्र पशुपतिरथोऽग्रः सह महान् तथा भीमेशानविति यदभिधानष्टकमिदम् अमुष्मिन् प्रत्येकं प्रविचरति देवश्रुतिरपि प्रियायास्तस्मै धाम्ने प्रणिहितनमस्योऽस्मि भवते नमो नेदिष्टाय प्रियदवदविष्टाय च नमो नमः क्षोदिष्ठाय स्मरहरमहिष्ठाय च नमः नमो वर्षिष्ठाय त्रिनयनयविष्ठाय च नमो नमः सर्वस्मै ते तदिदमिति शरूवाय च नमः बहुलरजसे विश्वोत्पत्तौ भवाय नमो नमः त
प्रबलतमसे तत्संहारे हराय नमो नमः। जनसुखकृते सत्वोद्रिक्तौ मृडाय नमो नमः। प्रमहसि पदे निस्त्रैगुण्ये शिवाय नमो नमः। कृशपरिणचि चेत क्लेशवश्यङ्क्वचेदम् क्वच तव गुणसीमो लङ्घिनी शश्वदृद्धिः। इति चकितममन्दीकृत्य माम् भक्तिराधात् वरदचरणयोस्ते वाक्यपुष्पोपहारम्। असितगिरिसमम् स्यात् कज्जलम् सिन्धुपात्रे सुरतरुवरशाखा लेखनी पत्रमुर्वी। लिखति यदि गृहीत्वा शारदा सर्वकालम् तदपि तव गुणानाम् ईशपारम् नयाति। असुरसुरमुनीन्द्रैः अर्चितस्येन्दुमौलेः ग्रथितगुणमहिम्नो निर्गुणस्येश्वरस्य। सकलगुणवरिष्ठः पुष्पदन्ताभिधानः रुचिरमलघुवृत्त्यैः स्तोत्रमेतच्चकार। अहरहर नवद्यम् दुर्जटे स्तोत्रमेतत् पठति मरमभक्त्या शुद्धचित्तः पुमान्यः। स भवति शिवलोके रुद्रतुल्यस्तथात्र प्रचुरतरधनायुः पुत्रवान् कीर्तिमांश्च। महेशान्नापरो देवो महिम्नोपापरास्तुतिः। अघोरान्नापरो मन्त्रो नास्ति तत्त्वम् गुरोः परम्। दीक्षादानम् तपस्तीर्थम् ज्ञानम् यागादिका क्रियाः महिम्नस्तव पाठस्य कलाम् नार्हन्ति षोडशी। कुसुमदशन नाम सर्वगन्धर्वराजः शिशुशशधरमौलेः देवदेवस्य दासः। स खलु निजमहिम्नः भ्रष्ट एवास्य रोषात् स्तवनमिदमकाशीत् दिव्य दिव्यम् महिम्नः। सुरगुरुमभिपूज्य स्वर्गमोक्षैकहेतुम् पठति यदि मनुष्यः प्राञ्जलिर्नान्यचेताः। व्रजति शिवसमीपम् किन्नरैस्तूयमानः स्तवनमिदममोघम् पुष्पदन्तप्रणीतम्। आसमाप्तमिदम् स्तोत्रम् पुण्यम् गन्धर्वभाषितम् अनौपम्यम् मनोहारी शिवमेश्वरवर्णनम्। इत्येषा वाङ्मयी पूजा श्रीमच्छङ्करपादयोः अर्पिता तेन देवेशः प्रीयताम् मे सदाशिवः। तव तत्त्वम् न जानामि कीदृशोऽसि महेश्वर यादृशोऽसि महादेव तादृशाय नमो नमः। एककालम् द्विकालम् वा त्रिकालम् यः पठेन्नरः सर्वपापविनिर्मुक्तः शिवलोके महीयते। श्रीपुष्पदन्तमुखपङ्कजनिर्गतेन स्तोत्रेण किल्बिषहरेण हरप्रियेण कण्ठस्थितेन पठितेन गृहस्थितेन सुप्रीणितो भवति भूतपतिर्महेशः। सुप्रीणितो भवति भूतपतिर्महेशः।